नमो नमः श्रीमात्रे नमः। ओम खं ब्रह्म। अद्य वयं भारतीयवैज्ञानिकाः इत्यस्य विषयस्य त्रयोदशभागस्य विषये आलोचनां कुर्मः। एतस्य त्रयोदशभागस्य विषयस्य नाम भवति वैज्ञानिकाः द्रुद्धबलाः। तर्हि अयान्तु विषयारम्भं कुर्मः। द्रुद्धबलाः मध्यकालीन भारते महान् चिकित्सकाः आसीत्। तस्य कालः 900 विक्रम संवत्सरम् आसीत्। तज्जन्म पैचनपुरम् इत्युक्ते पंजोर काश्मीरे अभवत्। तस्य पितुः नाम कपिलबाला आसीत्। चरकस्य चरकसंहितां स सम्पादयामास। चरकसंहितायाः कानिचन पुस्तकानि जीर्णान्यासन्। अतः तेषां पुस्तकानां समुचितसंकलनेन साकं सम्पादनम् अपि अयं द्रुद्धबलः कारयामास। अतः द्रुद्धबलः योग्यः तथा प्रभावी च आसीत्। अस्य महतः कार्यस्य कृते आयुर्वेद जगन्निकटे सदा ऋणी भवति स द्रुद्धबलः। अतः अद्य एतावत् पर्यन्तं त्रयोदशभागस्य विषये आलोचनां कृतवन्तः। श्वः चतुर्दशभागस्य विषये आलोचनां करिष्यामः। अस्मात् सर्वेभ्यः धन्यवादाः। नमो नमः।